ओम श्री गुरुभ्यो नमः। ओम श्री गुरुभ्यो नमः। श्री कृष्णाय परमात्मने नमः। श्रीमद्भगवद्गीता अथ तृतीयोऽध्यायः कर्मयोगः। Good. Now we are practicing chapter 3, 20th verse. Repeat after me 3 times. Okay, ma'am. Good. कर्मणैव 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 हि संसिद्धिम् कर्मणैव हि संसिद्धिम् कर्मणैव हि संसिद्धिम् कर्मणैव हि संसिद्धिम् 3 times. कर्मणैव हि संसिद्धिम् कर्मणैव हि संसिद्धिम् कर्मणैव हि संसिद्धिम् आस्थिता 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 जनकादयः जनकादयः आस्थिता जनकादयः आस्थिता जनकादयः आस्थिता जनकादयः 3 times. आस्थिता जनकादयः आस्थिता जनकादयः आस्थिता जनकादयः कर्मणैव हि संसिद्धिम् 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 आस्थिता जनकादयः Very good. लोकसंग्रहमेवापि लोकसंग्रहमेवापि सम्पश्यन् सम्पश्यन् कर्तुमर्हसि सम्पश्यन् कर्तुमर्हसि सम्पश्यन् कर्तुमर्हसि सम्पश्यन् कर्तुमर्हसि सम्पश्यन् कर्तुमर्हसि सम्पश्यन् कर्तुमर्हसि लोकसंग्रहमेवापि सम्पश्यन् कर्तुमर्हसि लोकसंग्रहं लोका is not there. लोकसंग्रहमेवापि सम्पश्यन् कर्तुमर्हसि लोकसंग्रहमेवापि सम्पश्यन् कर्तुमर्हसि लोकसंग्रहमेवापि सम्पश्यन् कर्तुमर्हसि लोकसंग्रहमेवापि सम्पश्यन् कर्तुमर्हसि Good. कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः लोकसंग्रहमेवापि सम्पश्यन् कर्तुमर्हसि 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 कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः
लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि वेरी गुड हरि ओम तत्सत